ॐ श्रीमात्रे नमः ॐ श्रीवाराहीदेव्ये नमः श्रीमहावाराह्य अष्टोत्तरशतनामावली ॐ वराहवदनायै नमः ॐ वाराह्यै नमः ॐ वररूपिण्यै नमः ॐ क्रौडाननाय नमः ॐ कोलमुख्यै नमः ॐ जगदम्बायै नमः ॐ तारुण्यै नमः ॐ विश्वेश्वर्यै नमः ॐ शङ्खिन्यै नमः ॐ चिक्रिण्यै नमः ॐ खड्गशूलगदाहस्ताय नमः ॐ मुसलधारिण्यै नमः ॐ हलसकादिसमायुक्ताय नमः ॐ भक्तानाम् अभयप्रदाय नमः ॐ इष्टार्धदायिन्यै नमः ॐ घोराय नमः ॐ महाघोराय नमः ॐ महामायायै नमः ॐ वार्ताल्यै नमः जगदीश्वर्यै नमः ॐ अन्धे अन्धिन्यै नमः ॐ रुन्धेरुन्धिन्यै नमः ॐ जम्भे जम्भिन्यै नमः ॐ मोहे मोहिन्यै नमः ॐ स्तम्भे स्तम्भिन्यै नमः ॐ देवेश्यै नमः ॐ शत्रुनाशिन्यै नमः ॐ अष्टभुजायै नमः ॐ चतुर्हस्तायै नमः ॐ उन्मत्तभैरवाङ्कस्थाय नमः ॐ कपिललोचनायै नमः ॐ पञ्चम्यै नमः ॐ लोकेश्यै नमः ॐ नीलमणिप्रभायै नमः ॐ अञ्जनाद्रिप्रतिकाशाय नमः ॐ अञ्जनाद्रिप्रतिकाशाय नमः ॐ सिंहारूढायै नमः ॐ त्रिलोचनायै नमः ॐ श्यामलायै नमः ॐ परमायै नमः ईशान्यै नमः ॐ नीलायै नमः ॐ इन्दीवरसन्निभाय नमः ॐ घनस्तनसमोपेताय नमः ॐ कपिलायै नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जयद्धारिण्यै नमः ॐ भक्तोपद्रवनाशिन्यै नमः ॐ सगुणायै नमः ॐ निष्कलायै नमः ॐ विद्यायै नमः ॐ नित्यायै नमः ॐ विश्वशङ्कर्यै नमः ॐ महारूपायै नमः ॐ महेश्वर्यै नमः महेन्द्रितायै नमः ॐ विश्वव्यापिन्यै नमः ॐ देव्यै नमः ॐ पशूनाम् अभयङ्कर्यै नमः ॐ कालिकायै नमः ॐ भयदायै नमः ॐ बलिमांसमहाप्रियायै नमः ॐ जयभैरव्यै नमः ॐ कृष्णाङ्गायै नमः ॐ परमेश्वरवल्लभायै नमः ॐ सुधायै नमः ॐ स्तुत्यै नमः ॐ सुरेशान्यै नमः ॐ ब्रह्मादिवरदायिन्यै नमः ॐ स्वरूपिण्यै नमः ॐ सुराणाम् अभयप्रदायै नमः ॐ वराहदेहसम्भूताय नमः ॐ श्रोणीवरालसे नमः ॐ क्रोधिन्यै नमः ॐ नीलस्यायै नमः ॐ शुभदायै नमः ॐ अशुभवारिण्यै नमः ॐ शत्रोणां वाक्स्तम्भनकारिण्यै नमः ॐ शत्रूणां गतिस्तम्भनकारिण्यै नमः ॐ शत्रूणां मतिस्तम्भनकारिण्यै नमः ॐ शत्रॄणाम् अक्षिस्तम्भनकारिण्यै नमः ॐ शत्रूणां मुखस्तम्भिन्यै नमः ॐ शत्रूणां जिह्नस्तम्भिन्यै नमः ॐ शत्रॄणां निग्रहकारिण्यै नमः ॐ शिष्टानुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयंकर्यै नमः ॐ सर्वशत्रुसाधनकारिण्यै नमः ॐ सर्वशत्रुविद्वेषणकारिण्यै नमः ॐ वैरविप्रियाय नमः ॐ मन्त्रात्मिकाय नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्यै नमः ॐ पीठात्मिकाय नमः ॐ देवदेव्यै नमः ॐ श्रेयस्कर्यै नमः ॐ चिन्तितार्थप्रदायिन्यै नमः ॐ भक्तालक्ष्मीविनाशिन्यै नमः ॐ संपत्प्रदायै नमः सौख्यकारिण्यै नमः ॐ बाहुवाराह्यै नमः ॐ स्वप्नवाराह्यै नमः ॐ भगवत्यै नमः ॐ ईश्वर्यै नमः ॐ सर्वाराध्यायै नमः ॐ सर्वमयायै नमः ओं सर्वलोकात्मिकायै नमः ॐ महिषासनायै नमः ॐ बृहद्वारायै नमः इति श्रीमहावाराह्यष्टोत्तरशतनामावलिः सम्पूर्णं ना वीडियो कनक मिकैते तपक लैक् षेर् चि सब्स्क्रैब् चेण् నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం నమో వారాహి దేవి నమ అని కామెంట్ చేయండి ఈ వారాహి అష్టోత్తర శతనామావళిని నిత్యం విన్నవారికి కష్టాలనేవి దరి చేరవు ఎల్లప్పుడూ రక్షణ కవచంలో ఉండి రక్షిస్తుంది ఆ తల్లి తప్పకుండా ప్రతిరోజు వినండి